हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 32तमं दिनम्। अत्र अग्रिमं सूत्रं वर्तते आदेः परस्य। अत्र एतावत्पर्यन्तं किम् उच्यते? प्रथमं सूत्रं किं वदति? यत्र यत्र आदेशः भवति सर्वत्र आदेशः स्थानिनः अन्तिमवर्णस्य स्थाने भवति इति प्रथमसूत्रस्य अर्थः। तद्वदेव निदादेशस्यापि तद्वदेव भवति इति अत्र ङिच्छासूत्रं वदति। अत्र किम् उच्यते? यत्र यत्र आदेशे ङित् वर्णः वर्तते तत्र सर्वत्रापि आदेशः अन्तिमवर्णस्य स्थाने भवति इति ङिच्छा इत्यस्य सूत्रस्य अर्थः। इदानीम् आदेः परस्य इत्येतत् सूत्रं पश्यामः। अत्र आदेः परस्य यत्र यत्र आदेशः परशब्दस्य अथवा परवर्णस्य आदेशः यत्र यत्र भवति तत्र सर्वत्र आदेशः परवर्णस्य अथवा परशब्दस्य आदिमवर्णस्थाने भवति इति अस्य अर्थः। अत्र सर्वत्र पश्यन्तु, तद् औ इत्यत्र तद् तदादिनामः इत्यनेन तद् इति स्थानी भवति। स्थानिनः स्थाने आदेशः अत्र भवति। पुनः अत्र वृद्धजाया, अत्र जायायाः णिङ् आदेशः भवति इति उच्यते। अतः जाया इति स्थानी भवति, तत्र णिङ् आदेशः भवति। परन्तु अत्र आदेः परस्य इत्यत्र स्थानिनः आदेशः न भवति। स्थानिनः परं यदस्ति तस्य आदेशः भवति। यत्र यत्र स्थानिनः परं विद्यमानस्य शब्दस्य अथवा अङ्गस्य आदेशः यत्र यत्र भवति तत्र तस्य अङ्गस्य आदिमवर्णस्य भवति इति अर्थः। So it may be little confusing now. Let me show you some example. अत्र पश्यन्तु, अत्र सम् प्लस् अप् इति उदाहरणम् एकं दृश्यते। अत्र सम् प्लस् अप् इत्यत्र यत्र यत्र अत्र अप् इति शब्दः, अप् शब्द कः अर्थः? जलम् इति अर्थः। अप् शब्दस्य अर्थः जलम् इति अर्थः। यत्र यत्र उपसर्गात् परम् अप् शब्दः भवति तदानीम् अप् शब्दस्य ईत् आदेशः भवति इति नियमः। अत्र अप् शब्दस्य कश्चन नियमः वर्तते। तेन यत्र यत्र दिविशब्दात् परम् अप् अथवा अन्तरशब्दात् परम् अप् अथवा उपसर्गात् परम् अप् यत्र यत्र भवति तत्र सर्वत्र अप् शब्दस्य ईत् आदेशः भवति इति नियमः। So we don't need to remember really what this actually means, but all we need to know is whenever up shabda comes after upasarga, then the eep adesha comes for up. Okay, that's what you need to remember. So atra pashyamah chet atra सम् इति उपसर्गस्य स्थाने ईत् आदेशः न कृतः। अयम् ईत् आदेशः सम् उपसर्गात् परं विद्यमानस्य अप् शब्दस्य ईत् आदेशः अवगम्यते इति मन्ये। So the ईत् आदेशः is not for some or any other sthani. It is for some word which is present after this sum, which comes later. Right, so such a adesha happens in the beginning of that anga. So here ईत् आदेशः अप् शब्दस्य भवति। अत्र अप् शब्दस्य आदिमः वर्णः अकारः, तत्र अकारस्य स्थाने ईत् आदेशः भवति। अतः सम् प्लस् ईत् प्लस् पकार। अतः अत्र किम् उच्यते? यत्र यत्र सम् उपसर्गः भवति तस्मात् परं यत्र अप् शब्दः भवति अप् स्थाने ईत् आदेशः भवति इति नियमः। अत्र अप् शब्दः परशब्दः वर्तते। यत्र यत्र परशब्दस्य आदेशः भवति तदानीं परशब्दस्य आदिमवर्णे सः आदेशः भवति इति आदेः परस्य अर्थः। सो परस्य शब्दस्य आदिवर्णस्थाने आदेशः भवति इति अर्थः। अतः अत्र आप् स्थाने ईद् आदेशः भवति चेत् अकारस्य स्थाने ईत् आदेशः भवति। तेन सम् प्लस् ईत् प्लस् पकारः।
पुनः तत्र तकारस्य लोपः इत्संज्ञया भवति, पुनः ईप् इति भवति, सम् प्लस् ईप्, अत्र समीप् प्लस् तत्र अकारः कश्चन भवति, बहुव्रीहि समासे अकारः तत्र भवति, तेन समीप इति शब्दः सिद्ध्यति. I think this is a very familiar word that we use very regularly, the samipa word, and that is derived this way. The samipa means nikata iti artha, nikata arte samip shabdah bhavati. Atra vigraha vakyam kim bhavati? Sangataha apaha yatra tatsthanam samipam. Yatra apaha sangataha santi tatsthanam samipam iti. Yatra jalam labhyate tatsthanam समीपम. यत्र जलं न लभ्यते इत्युक्ते जलं यत्र दूरे अस्ति तत् स्थानं समीपं नास्ति, यत्र जलं निकटे अस्ति तत् स्थानं समीपं. So that's the actual etymological meaning of this, but now in the Rudyartha we use samipa to indicate nearness, but actual meaning is where the water is near, that place is samipam, but we use generally everywhere now in the meaning of near. अस्तु, अत्र पश्यामः, पुनः अत्र एकवारं पश्यामः. अत्र अप् शब्दस्य स्थाने ईत् आदेशः कृतः. अप् शब्दः परशब्दः वर्तते. यत्र यत्र परशब्दस्य स्थाने आदेशः भवति तदानीं सः आदेशः तस्य शब्दस्य आदिमस्य वर्णस्य स्थाने भवति, तेन ईत् प्लस् पकारः, अतः ईप् इति स्थितिः. पुनः समीप् प्लस् अकारः समीप इति रूपसिद्धिः. तद्वदेव अत्र द्वि शब्दस्य अपि भवति, द्वि प्लस् अप्. अत्रापि अत्र द्वि शब्दः अप् शब्दात् पूर्वं भवति, तदानीम् अप् शब्दस्य ईतादेशः भवति, तेन द्वि प्लस् ईत् प्लस् पकारः, द्वि प्लस् ईप, द्वीप इति शब्दम्. अत्र द्वीपम् इति वदामः खलु, द्वीपः इति, तत् ऐलाण्ड् इति वदामः खलु, तत्र द्वीपशब्दः अपि एतादृशः एव. अस्तु, इदानीम् अन्तिमं प्रकारं वयम् एकवारं पश्यामः. तत्र सूत्रं वर्तते अनेकाल्शित् सर्वस्य इति एकं सूत्रम्. अनेन किम् उच्यते? अत्र सर्वस्य आदेशः भवति, अत्र सम्यक् ज्ञायते. अत्र अनेकाल्शित् सर्वस्य, यत्र आदेशः अनेकाल् भवति अथवा शित् भवति, सः आदेशः सर्वस्य स्थाने सः आदेशः भवति इति अर्थः. अनेकाल् कः अर्थः? यस्मिन् आदेशे अनेक अल् वर्णाः सन्ति सः आदेशः अनेकाल्. The adesha which has more than one al varna. Al varna is any letter, swara or vyanjana, it doesn't matter. If it has more than one varna, then such adesha is anekal adesha. So if the adesha is anekal adesha or shit adesha or any adesha where the shakara is its sanyakaha. So hope you get it. Any adesha where shakara is its sanya, or any adesha where more than one letters are present. So in these two cases, that such adesha will come as a complete replacement for sthani. So in these cases, you will never hear any part of the sthani in the final form. So अनेकाल्शित् सर्वस्य इति एकं सूत्रं. तत्र उदाहरणम् एकं पश्यामः. अत्र उदाहरणम् अस् इति धातुः, अस्ति इति रूपं, लट्लकाररूपं. तत्र त्वा इति प्रत्यययोजनं कुर्मः चेत् तत्र अस् धातोः भू आदेशः भवति. अत्र अस् धातोः भू आदेशः भवति. अत्र भू आदेशं पश्यामः चेत् भू आदेशः अनेकाल् आदेशः. किमर्थं? तत्र वर्णद्वयम् अस्ति, तत्र एकः एव वर्णः नास्ति. तत्र भू इत्यत्र भकारः अस्ति, ऊकारः अस्ति, तत्र वर्णद्वयम् अस्ति. अतः वर्णद्वयम् अस्ति इति कारणेन सः आदेशः अनेकाल् आदेशः भवति. तादृशः आदेशः सर्वस्य स्थाने भवति, तेन अस् इति सम्पूर्णस्य रूपस्य भू आदेशः भवति. अत्र भू आदेशः अन्तिमवर्णस्य वा आदिमवर्णस्य वा न भवति, सम्पूर्ण अकारस्य सकारस्य उभयोः स्थाने भू आदेशः भवति. अतः अस् स्थाने भू भवति, तेन भू प्लस् त्वा भूत्वा इति रूपम्.
अतः अस्ति इत्यस्य त्वान्तं रूपं भूत्वा इति भवति. एतादृशमेव तत्र भवति विधानम्. एतत्तु अनेकाल् आदेशस्य उदाहरणं. तद्वत् एव षिदादेशस्य एकम् उदाहरणं पश्यामः. अत्र इदम् इति प्रातिपदिकं सर्वनामशब्दः. तत्र ह इति कश्चन तद्धितप्रत्ययः युज्यते. तत्र इदम् इत्यस्य इष् आदेशः भवति. अत्र पश्यन्तु, अत्र इष् आदेशे शकारः इत्संज्ञकः वर्तते. अत्र केवलम् इकारः एव अवशिष्यते. अत्र एकः एव वर्णः, परन्तु शकारः इत्संज्ञकः इति कारणेन अयम् आदेशः षित् आदेशः. शकारः इत् यत्र अथवा यस्य सः आदेशः इत् षित् आदेशः. अतः इदं स्थाने इष् भवति इत्यत्र अत्र इष् इति षिदादेशः भवति. तेन अनेकाश्चित् सर्वस्य इत्यनेन इदम् इति शब्दस्य सम्पूर्णस्य शब्दस्य इष् आदेशः भवति. तेन इष् प्लस् ह, शकारस्य इत्संज्ञा, इकारः अवशिष्यते. इकार प्लस् हकारः इह इति रूपम्. इह इत्युक्ते अत्र इति अर्थः. इदानीम् अवगम्यते इति मन्ये. अत्र उदाहरणद्वयम्. अत्र एकम् उदाहरणम् अनेकाल् आदेशस्य, अपरम् उदाहरणं षिदादेशस्य. इदानीम् अत्र आगच्छामः. ङिच्छ इत्यत्र निङ् इति आदेशः खलु. अत्र अनेन एव अलोन्त्यस्य इत्यनेनैव कार्यं भवति. तथापि ङिच्छ इत्यस्य सूत्रस्य आवश्यकता का अस्ति इति चेत्, ङिच्छ इत्यत्र विधीयमानम् आदेशं पश्यन्तु. अत्र निङ् इति आदेशः. अयम् आदेशः अनेकालादेशः. अत्र अस्मिन् आदेशे अनेक वर्णाः सन्ति. नकारः, इकारः, अनन्तरं ङकारः, एवं वर्णत्रयं तत्र वर्तते. अतः अत्र अनेकाल् आदेशः इति कारणेन सर्वस्य आदेशः मा भूत् इति आशयेन तत्र ङिच्छ इति सूत्रस्य अवतरणं तत्र भवति. तेन ङिच्छ इति अनेन सूत्रेण अन्त्यस्य आदेशः भवति. यदि एतत् सूत्रं न भविष्यत् तर्हि अनेकाल्षित् सर्वस्य इत्यनेन सम्पूर्णस्य जायायाः शब्दस्य अयं निङ् आदेशः अभविष्यत्. अतः अत्र ङिच्छ इति सूत्रम् आवश्यकम्. So hope this is now clear. Why we need ङिच्छ when alontyasya itself is enough to cover that? That's because in the anekalshit sarvasya with that sutram, if any adesha if it contains more than one letters, that will be a replacement for entire sthani. Correct? So, but to differentiate from there, wherever the nakara is it, such an adesha will be an adesha for only the last letter. It's adesha for the last letter. So that's why we need this ङिच्छ sutra. So evam atra चत्वारि सूत्राणि आदेशविधाने सन्ति. यदि एतानि सूत्राणि सम्यक् अवगम्यन्ते तत्र आदेशविधानं सरलं भवति. अत्र एतत् सूत्रम् आदेः परस्य एतत् सूत्रं व्यञ्जनसन्धिप्रकरणे अस्माकं लघुसिद्धान्तकौमुद्याम् अस्ति. परन्तु तथापि अत्र युज्यते इति कारणेन मया अत्र योजितम्. अस्माकं पाठ्यक्रमे अनेकाल्षित् सर्वस्य एतत् सूत्रमस्ति. तथा ङिच्छ सूत्रम् अस्मिन् प्रकरणे एतत् सूत्रद्वयम् अत्र अस्मिन् प्रकरणे वर्तते. अस्तु, अत्र प्रश्नाः सन्ति वा? ङिच्छ इति भवति न वा? तत्र निङ् इति आदेशः भवति चेत् निङ् similarly there are other words with other adeshas with ing as antima varna, then it is applicable to this correct adesha vidhi. Okay, yes, that's right. So such adeshas will happen at the last place. Okay, astu तदनन्तरं सम् प्लस् ईत् तत्र पुनः वक्तुं शक्नोति महोदय. तत्र समीप तत्र अ इति वर्णस्य स्थाने ईत् आगच्छति. तत्र त् इत्यस्य लोपः भवति, अतः समीपः भवति. आम् सम्यक्. आम्, समीप् इति भवति. पुनः तत्र अन्यः टच् प्रत्ययः कश्चन भवति, अन्यः प्रत्ययः भवति, तेन अकारः भवति, समीप इति रूपम्. अस्तु,
धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।